पठितवन्तः इति चिन्तयित्वा अग्रे सरामः। नमः सर्वेभ्यः। माधुरी भगिनी तत्र प्रथमं श्लोकं वदति वा? पठामि संस्कृतम्। आं महोदय। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक्। तर्हि गतसप्ताहे वयं तत्र अन्वयरचना इत्युक्ते द्वितीयपाठे भगवद्गीताश्लोकाः तत्र अन्वयरचना कथं भवति तद् पठितुं वयं तत्र प्रयत्नं कृतवन्तः। तर्हि इदानीं वयं तत्र अग्रे सरामः। इत्युक्ते तत्र एकं श्लोकं वयं पठितवन्तः, इतोपि तत्र श्लोकद्वयमस्ति। श्लोकद्वयं वयं परिशील्य अग्रे सरामः। अस्तु, तर्हि प्रथमं तु गतसप्ताहे अहम् उक्तवान् आसं गृहपाठरूपेण एतद् कुर्वन्तु इति। सो भवन्तः कर्तुं शक्तवन्तः वा, कृतवन्तः वा किम्? सो तत्र किम् आसीत् गृहपाठः गत सप्ताहे। सो तत्र तु किम् आसीत् एतावत्पर्यन्तं अन्वयरचना श्लोकं तदेव खलु? सत्यं सत्यं। तत्र अहम् उक्तवान् आसम् एतावत्पर्यन्तं यत् पठितवन्तः तत् सर्वम् एकवारं वा पठन्तु इति। इत्युक्ते तद् लैक् स्टाण्डिङ्ग् होम्वर्क् रूपेण भवति। सो किं भवत्यः पठितवन्तः वा पेजस् 1 to 34? तत् कष्टकरमेव प्रश्न महोदय। मौनं मौनं सम्मतिसूचकम् इति वा, अथवा मौनं कार्यं न कृतम् इति वा? किमपि अत्र वक्तुं साहसं नास्ति महोदय। अन्वयरचना तु प्रयत्नं कृतवती। अस्तु, तर्हि अस्तु, पठनं तु करणीयं, नो चेत् पुनः पुनः पठनेन एव विषयाः अत्र तिष्ठन्ति, नो चेत् न तिष्ठन्ति तत्र। अस्तु, कृपया तत् कुर्वन्तु। अनन्तरं प्रथमपाठे द्वितीयपाठे च सूचितानि सुभाषितानि प्रतिदिनं पठन्तु इति अहम् उक्तवान् आसम्। पठितवन्तः वा सुभाषितानि? आं न किम्? अस्तु, तर्हि वयम् अत्र तानि सुभाषितानि एकवारम् अत्र पठामः, अस्तु वा? तत्र प्रथमपाठे तत्र काव्यकथा तत्पूर्वं चतुर्थः अंशः प्रथमपाठे। अत्र मम पुस्तके तु नवमः पुटः 9th पेज् 9 तत्र। सो एकैकं सुभाषितं पठतु। भवती शीतल भगिनी, भवती पठति वा? दम्भेन लोभेन दम्भेन लोभेन धिया ह्रिया वा प्रायो विनीतो जन एष सर्वः। वैराग्यस्त्वा हृदयं विनीतं वैराग्यतस्त्वा हृदयं विनीतं नरं वरं दुर्लभमेव मन्ये। एकक्षणं। क्षम्यतां भगिनि, पुनः वदतु। तत्र कश्चित् जनः दूरवाणीं करोति स्म। दम्भेन लोभेन भिया ह्रिया वा प्रायो विनीतो जन एष सर्वः। वैराग्यतस्त्वा हृदयं विनीतं नरं वरं दुर्लभमेव मन्ये। वैराग्यतः इति अस्ति। वैराग्यतस्त्वा तत्र तु आहृदयम् इति किल तत्र। वैराग्यतस्त्व क्षम्यतां वैराग्यतस्त्वा हृदयं विनीतं। हृदयं तत्र किञ्चित् पास् करणीयम्, अनन्तरं विनीतम् इति वक्तव्यम्। अस्तु, सम्यक्। तर्हि माधवी भगिनी, यथा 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 एकेन चक्रेण यथा
ह्येकेन चक्रेण न रथस्य गतिर्भवेत् एवं पुरुषकारेण विना दैवं न सिद्ध्यति। सम्यक्। विजया भगिनी द्वितीयपाठे मम पुस्तके तु पेज् नम्बर् 30 भवति। तत्र महोदय तत्र हे नास्ति खलु? ह्येकेन ह्यो हि ह्यो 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 नास्ति हि ए तत्र ये ह्येकेन हकारः यकारः एकारः ओकारः श्लोके श्लोके नास्ति। श्लोके ह्यो खलु तत् अक्षरं ह्या तदक्षरं ह्या अग्रे एकारं एक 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 तत्र हकारः अस्ति अस्तु वा ह अस्तु वा शीतल भगिनी हकारः अस्ति किल तत्र सो तत्र तु हि इति अस्ति तत् अहम् अवगच्छामि महोदय परन्तु तत् अक्षरं हे तदेव इत्युक्ते हे अक्षरस्य उपरि एव तिष्ठति खलु एकक्षणम् अत्र पश्यतु अत्र वयं तद् पश्यामः तद् कथं भवति इति अस्तु वा सो तर्हि तत्र एतत् स्वीकुर्मः अत्र गच्छामः अत्र गत्वा अत्र पश्यतु भगिनी किञ्चित् टीनेजर् इव मा आचरतु एकक्षणम् एकक्षणं तिष्ठतु एकक्षणं तिष्ठति चेत् किमपि न भवति अस्तु भगिनि अत्र एवमस्ति एतत् किमपि दर्शयति अस्तु सो तर्हि एवम् अस्ति किल द्रष्टुं शक्नोति वा आम् आं महोदय सो तर्हि अत्र किमस्ति एवम् अस्ति इति अस्ति किल तत्र एवम् अस्ति किल तत्र आम् अस्तु तर्हि अत्र किं भवति अत्र हकारः इकारः एकारः अत्र इकारः अस्ति किल अत्र किं भवति यकारः आगच्छति ह प्लस् य प्लस् ए किमर्थं तत्र इकारस्य स्थाने यकारः यण् सन्धिः भवति अस्तु वा तेन किं भवति ह्यः इति भवति तद् ह्य ह्या हि ह्यु ह्यू अनन्तरं ह्यु तत्र ह्यु प्रायः कथं लेखनीयम् अहं न जानामि एवं सत्यम् अनन्तरं हे इति भवति अस्तु वा फैन् ह्यो कथं भवति एवं भवति इतोपि तत्र एकं द्रष्टुं शक्नोति वा अत्र एतत् कुर्मः एतेन भवति द्रष्टुम् इतोपि अत्र 48 कुर्मः पश्यतु अत्र एतत् है इतः निष्कासयामः अत्र पश्यतु हे ह्यो पश्यतु अवगतं महोदय अहम् आम् अथवा न अहं दोषं कृतवती तदेव तत्र ह्योकेन इति अहं पठितवती हेकेन हि प्लस् हेकेन यथा हेकेन चक्रेण न रथस्य गतिर्भवेत् एवं पुरुषकारेण क्षम्यताम् एवं पुरुषकारेण विना एवं पुरुषकारेण विना दैवं न सिद्ध्यति इति अस्तु वा आम् भगिनी शीतल भगिनी मीट् मध्ये अस्ति अस्तु चिन्ता नास्ति महोदय अवगतं महोदय अस्तु धन्यवादः मम कृते कन्फर्मेशन् आगच्छति तावत्पर्यन्तम् अहं पृच्छन् भवामि किम् अवगतवती वा अवगतं महोदय अस्तु सम्यक् विजया भगिनी द्वितीयपाठे
तत्र चतुर्थ अंशे प्रथमं सुभाषितं पठतु। दानं भोगो महोदय। हा सत्यं। दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। सो तत्र दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति इति तत्र सुभाषितम्। चतुर्थमहमेव पठामि। व्यसनानन्तरं सौख्यं स्वल्पमप्यधिकं भवेत् काषाय रसमासाद्य स्वादु अतीव स्वाद्वतीव स्वाद्व इति तत्र भवति। स्वाद्वतीवाम्बु विन्दते इति अवगतं? तो शीतल भगिनी पुनः अत्रापि यथा पूर्व तत्र हेकेन तत्र एण् सन्धिः अत्रापि एण् सन्धिः परन्तु अत्र तु उकारस्थाने वकारः स्वादु अतीव इति स्वादु प्लस अतीव स्वाद् प्लस उ प्लस आ उ स्थाने वकारः स्वाद्व अनन्तरम् आ स्वाद्व इति भवति। अस्तु आम् महोदय धन्यवादः। तो तत्र किमर्थं सुभाषितानि वयं पठामः इति प्रश्नः तत्र प्रतिदिनं। प्रथमं किं भवति इदानीमेव भवत्यः ज्ञातवन्तः तत्र कदाचित् एतादृश अक्षराणि तत्र भवन्ति यत् वयं सामान्यतया तत्र न वदामः न लिखामः। तदर्थमेव यदा पठामः तेन अभ्यासः भवति अस्माकं। तेन तत्र गीताश्लोकाः भवन्तु अन्य श्लोकाः भवन्तु स्तोत्रं भवतु अथवा अन्यत् किमपि भवतु यदा इत्युक्ते विना क्लेशं पठितुं शक्नुमः अभ्यासः भवति। तर्हि पदच्छेदं कृत्वा पठामः वा अथवा श्लोकयुक्तेन यथा श्लोके अस्ति तथा पदच्छेदः इत्युक्ते अन्वयरचनाक्रमः इत्यादिकं तत्र भवति। तन्निमित्तम् अन्वयरचनापाठः अस्ति किल। तत्र किं वदामि इत्युक्ते प्रश्नः आगच्छति ओ पठनं नाम यत्किमपि पठामः किल किमर्थं सुभाषितं भगवद्गीता श्लोकाः सन्ति काव्यकथा अस्ति तदपि पठित्वा वयं पठनाभ्यासं कर्तुं शक्नुमः किल। आं कर्तुं शक्नुमः परन्तु सुभाषितानि यदा पठामः पुनः पुनः तानि सुभाषितानि अत्र तिष्ठन्ति। अनन्तरं यदा उदाहरणं वर्गे भवेत् अथवा वयम् अस्माकं बालैः सह सम्भाषणं कुर्मः अन्यैः सह सम्भाषणं कुर्मः एतानि सुभाषितानि आगच्छन्ति। तत्र एतेन अस्माकं किं वदामः तत्र भाषणं यद् भवति तद् इतोपि सम्यक् भवति तत्र। तदर्थमेव तद् तत्र किं वदामि द्वितीयं लक्ष्यं। प्रथमं लक्ष्यं तु पठनमेव। सुभाषितेषु किं भवति सुभाषितानि तु उदाहरणं भगवद्गीता भवतु रामायणं भवतु तत्र कश्चित् प्रकारः भवति श्लोकानाम् इत्यादिकं परन्तु सुभाषितानि तु भिन्नैः रचितानि सुभाषितानि। तेन किं भवति तत्र पदसंयोगः इत्यादिकं किञ्चित् भिन्नप्रकारेण भवति तत्र। सो तदर्थमेव वयं सुभाषितानि पठामः इति अहं वदामि। अस्तु वा? प्रतिदिनं पठन्तु तेन तत्र अस्माकं भाषासु वदन्ति जिह्वाचालनम् इति वदन्ति। जिह्वाचालनं न जानामि भवतां भाषासु तथा अस्ति वा इति। अस्माकं कन्नडभाषया नालिगे जिह्वा ಹೊರಳದು मीन्स् चालनम् इति तत्र इत्युक्ते
यथा यदा वयं तत्र क्लिष्टानि पदानि पठामः तदा तद् जिह्वा भिन्नेषु स्थानेषु चलति किल अन्तः सो तेन अस्माकं पठनम् इतोपि सुष्ठु भवति गच्छता कालेन सो तदर्थमेव पुनः पुनः पठनम् अपेक्षितम् उदाहरणम् अहम् इदानीमेव आरम्भे पृष्टवान् तत्र भवन्तः शिक्षापुस्तके पेज् 1 to 34 पठितवन्तः इति सो भवन्तः भवत्यः सर्वाः मौनम् आचरितवन्तः इत्युक्ते तन्नाम मीन् तत्र जोक् रूपेण वदामि परन्तु कोऽपि तत्र सर्वं गद्यम् इत्यादिकं पठितुं न इच्छति सो न्यूनातिन्यूनं सुभाषितानि पठन्तु 4 सुभाषितानि प्रतिपाठं सत्यं यदा वयं ज्ञान पाठान् पठन्तः भवामः अग्रे पठामः इतोपि तत्र सुभाषितद्वयम् आगच्छति परन्तु यदा नूतनानि सुभाषितानि आगच्छन्ति किल तत्पूर्वं पूर्वं पठितानि सुभाषितानि कण्ठस्थीकृतानि भवन्ति तेन तद् न द्रष्टव्यमेव दानं भोगो नाशस्तिस्रो एवमेव आगच्छति सुभाषित संस्कृतश्लोकानां तदेव वैशिष्ट्यम् इत्युक्ते द्वित्रिवारं वदामः कण्ठस्थीकृतानि भवन्ति कण्ठस्थीकृताः भवन्ति श्लोकाः सो तदर्थमेव किमर्थमित्युक्ते तत्र किञ्चित् छन्दः भवति अक्षराणां संयोजनं तथा भवति इत्युक्ते कविः तथा लिखति श्लोकः इत्युक्ते कवित्वं तत्र एकरीत्या किल सो तेन न्याचुरलि तद् तथा श्लोकाः रचिताः भवन्ति येन द्वित्रिवारं पठामः अत्र तिष्ठति सः श्लोकः अस्तु वा अग्रे सरामः सो वयं तु तत्र प्रथम श्लोकस्य अन्वयरचना विषये दृष्ट्वा तु पाण्डवानीकं तद् पठितवन्तः इदानीं द्वितीयं तृतीयं श्लोकं च कुर्मः शीतलभगिनी वदन्ती आसीत् सा किञ्चित् प्रयत्नं कृतवती इति अन्येपि तथा कृतवन्तः वा अहमपि कृतवती अस्तु सरोजा भगिनी भवती तत्र पश्यैतां पाण्डुपुत्राणाम् अनन्तरम् अत्र शूरा महेश्वास श्लोकद्वयस्य अन्वयरचनां कृतवती वा गृहे आं महोदय कृतवती सम्यक् विजया भगिनी महोदय अहम् अद्य एव अस्तु चिन्ता मास्तु तर्हि शीतल भगिनी भवती तत्र पश्यैतां पाण्डुपुत्राणां केवलं श्लोकं पश्यतु श्लोकं पश्यन्ति पदच्छेदः कः इति वदतु अस्तु वा वयं यदा पठामः तथैव पठामः we will not look at पदविभागः right away केवलं श्लोकमेव पश्यामः पदविभागः तत्र स्यात् तद् न पश्यामः प्रथमं यावत् शक्यते तावत् श्लोकं दृष्ट्वा पदानि कानि सन्धिरहितानि पदानि कानि तद् चिन्तयामि भगिनि सो श्लोकमपि पठामि वा एकवारं सत्यं सर्वदा तत् करणीयमेव श्लोकं प्रथमं पठामः अनन्तरमेव पदच्छेदः भवती श्लोकं पठतु भवती पठतु भवती वदतु श्लोकं वदतु माधवी भगिनी भवती अनुवदतु लीड् एंड फॉलो अन्ये शृण्वन्तु भगिनी पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूम् यदा पादशः यदा वदतु अनुवदतु इति भवति पादशः अस्तु महोदय पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूम् व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता तर्हि प्रथमपादस्य शीतलभगिनी तत्र पदानि कानि प्रथमपादस्य एव पश्य एतां
पाण्डुपुत्राणाम् इति अस्ति। उत्तमं। माधवी भगिनी द्वितीयपादस्य। आचार्य महतीं चमूं। विजया भगिनी तृतीयपादस्य। म्यूट् मध्ये अस्ति भगिनी भवती। क्षम्यतां व्यूढां द्रुपदपुत्रेण व्यूढां द्रुपदपुत्रेण तद् पुत्रेण तृतीयपाद तावदेव। सरोजा भगिनी। तव शिष्येण धीमता। धीमता इति पदच्छेदः भवति। तत्र पश्य एतां, पश्य इति तत्र अन्तिमम् अक्षरम् अकारः, एतां तत्र ए इति अस्ति। सो आ प्लस् ए ऐ वृद्धिसन्धिः इति तत्र भवति। पूर्वं यथा अहम् उक्तवान्, वृद्धिः इति काचित् संज्ञा, वृद्धिसन्धिः इति एवम् अत्र भवति। वृद्धिः इत्युक्ते तत्र आ ऐ औ एतानि त्रीणि अक्षराणि, तेषां कृते वृद्धिः इति संज्ञा अस्ति। सो उदाहरणं वयं वदामः, वसुदेवः तस्य पुत्रः वासुदेवः इति। सो वसुदेव ततः वासुदेव आगतं, तत्र किं वदामः, वृद्धिः अस्ति इति वदामः। आकारः आकारः भवति, वृद्धिः इति वदामः। तत्र तु सन्धिः नास्ति, वृद्धिः इति वदामः। तथैव विनीता वैनतेयः इति वदामः। वि तत्र इ अस्ति, तत्र ऐ अभवत्, वृद्धिः इति वदामः। अस्तु वा? तथा तो तत्र वृद्धिसंज्ञा इति तत्र व्याकरणे अस्ति। अत्र तु वृद्धिसन्धिः। पश्य एताम्, अत्र तु अक्षरद्वयम् अपेक्षितम्। अनन्तरं तयोः मध्ये कश्चित् विकारः भवति, तदेव सन्धिः इति वदामः। अस्तु, सो पश्य कीदृशं पदं भगिनि? अहं वा महोदय? न शीतल भगिनी। क्रियासूचकपदं। क्रियापदं तत्र क्रियासूचक सत्यम्। अस्माकं कालं मध्ये 5th कालं मध्ये भवति। तत्र पश्य इति तत्र किं वदामः? सो प्रथमं तु तद् योजयामः। सत्यं सत्यं भवती सम्यक् एव उक्तवती। अस्माकं 5 कालम्स् भवन्ति। न जानामि विजया भगिनी गतसप्ताहे आगतवती वा अथवा वीडियो दृष्टवती वा इति। श्रुतवती। सो तत्र प्रथमाविभक्त्यन्तानि पदानि, द्वितीयाविभक्त्यन्तानि पदानि, अन्यविभक्त्यन्तानि पदानि, कृदन्तेतर अव्ययानि, अनन्तरं क्रियासूचकानि इति तत्र लिखामः। एवं 5 स्तम्भेषु भिन्नानि पदानि तत्र योजयन्तः भवामः। इदानीं पश्य इति 5मे स्तम्भे भवति। एतां, शीतल भगिनी। एतां द्वितीयाविभक्तिपदं एकवचनम् भवति। तत्र पश्य इत्यपि तत्र एकवचने अस्ति। मध्यमपुरुष एकवचनं। दुशिर् इति धातुः, परस्मैपदी धातुः, सकर्मकः। अनन्तरं पश्य इति तत्र लोट् लकारः, लोट् लकारे मध्यमपुरुषे एकवचने तत्र रूपम्। एतामिति दकारान्तः, तत्र तु एतद् शब्दः तत्र स्त्रीलिङ्गः। दकारान्तः स्त्रीलिङ्गः, एतद् शब्दः तत्र द्वितीया विभक्तिः एकवचनं। पाज भवत् महोदय। किञ्चित् क्लेशः अस्ति। किमपि अत्र पाज एव सङ्गणकं वा अन्तर्जालं वा स्थगितमस्ति इति मन्ये। पुनः आगतवान्। मम इंटरनेट् प्रायः श्रूयते वा इदानीं? अस्तु, सो पाण्डुपुत्राणां भवती प्रायः उक्तवती स्यात् तत्र षष्ठी बहुवचनं। पाण्डुपुत्रः, पाण्डोः पुत्रः पाण्डुपुत्रः,
तेषाम् इति पाण्डुपुत्राणाम् इति भवति अस्तु वा तत्तु अन्यविभक्तञ्च पदं तत्र तृतीयकालमध्ये योजयामः माधवी भगिनी भवती द्वितीय पादं स्वीकृत्य तत्र यानि पदानि सन्ति तेषां पदविभागं आचार्य अन्यविभक्तन्तपदम् अत्र सम्बोधन रूपे अस्ति सम्बोधन प्रथमः विभक्तिरूपं तृतीयकालं मध्ये अनन्तरं महतीं द्वितीयकालं मध्ये अत्र द्वितीय विभक्ति स्त्रीलिङ्गम् अस्ति महत् प्रातिपदिकम् अस्ति न अत्र तु ईकारान्तः स्त्रीलिङ्गः महती शब्दः ओ एवं वा तत्र किं भवति महत् इति पुल्लिङ्गे एकक्षणं महत् इति पुल्लिङ्गे नपुंसकलिङ्गे शब्दः अनन्तरं किं भवति स्त्रीप्रत्ययाः इति सन्ति तत्र केचन प्रत्ययाः सन्ति स्त्रीप्रत्ययाः इत्येव नाम तत्र किं भवति पुल्लिङ्गशब्दं स्वीकृत्य तत्र एवं इ अथवा आ उ इत्यादि तत्र योजयामः तेन स्त्रीलिङ्गशब्दाः ततः भवन्ति सो अत्र महती इति शब्दः ईकारान्तः स्त्रीलिङ्गः महती शब्दः द्वितीया विभक्तिः एकवचनान्तरूपम् अनन्तरं चमूमपि द्वितीया विभक्ति अत्र प्रातिपदिकं ऊकारान्तः स्त्रीलिङ्गः स्त्रीलिङ्गपदं वधू किल वधू वधू इव सत्यं सरयू नदी अस्ति किल सरयूः तदपि ऊकारान्तः स्त्रीलिङ्गः अस्तु सम्यक् द्वितीय तत्र विजया भगिनी तृतीयपादः व्यूढां द्वितीया विभक्ति द्विपदपुत्रेण तृतीया विभक्ति सो अन्य विभक्त्यानि तत् पर्याप्तं व्यूढाम् इति तत्र तु व्यूढां सो आकारान्तः स्त्रीलिङ्ग व्यूढ आकारान्तः स्त्रीलिङ्गः आकारान्तः स्त्रीलिङ्गः व्यूढा यथा सीता शब्दः तत्र एकरीत्या व्यूढा इति तत्र तु क्तान्तं तत्र व्यूढः व्यूढा व्यूढं तेषु लिङ्गेषु भवति परन्तु अत्र तु वयं नामपदत्वेन तथा स्वीकुर्मः अत्र इत्युक्ते क्रियासूचके न योजयामः तत्र वदामि किमर्थमिति अनन्तरम् अत्र तु सामान्य आकारान्त स्त्रीलिङ्गशब्दवत् स्वीकुर्मः व्यूढाम् अस्तु द्रुपदपुत्रेण तु तृतीया विभक्तिः एकवचनान्तरूपम् अस्तु वा सरोजा भगिनी चतुर्थः पादः तव दकारान्तः युष्मत् शब्दः सर्वनामशब्दः युष्मत् सर्वनामशब्दः षष्ठी एकवचनं त्रिषु तत्र तु पुल्लिङ्गे एव न तत्र तु लिङ्गं नास्ति तत्र पुरुषः भवतु महिला भवतु अथवा अन्यत् किमपि वस्तु भवतु तव इति वदामः तावदेव तत्र तु लिङ्गं न भवति त्रिषु लिङ्गेषु अपि समानं रूपम् अनन्तरं शिष्येण अकारान्तः शिष्यशब्दः पुल्लिङ्ग शिष्यशब्दः तृतीया विभक्ति अन्यत् विभक्त्यान्तं तृतीया एकवचनं सो तत्र यदा वयं शब्दविषये नामपदानां विषये वदामः पञ्च अंशाः कथं वदामः उदाहरणं शिष्येण एवं वक्तव्यम् अकारान्तः प्रथमम् अनन्तरं पुल्लिङ्गः तत्र अनन्तरं शिष्यशब्दः तथा वक्तव्यं प्रथमम् अन्तं किमिति अनन्तरं लिङ्गं किमिति अनन्तरं कः शब्दः इति तत्र सो शब्दः इति यः शब्दः यत् पदमस्ति
तद् पुल्लिङ्गे अस्ति। सो तदर्थमेव अकारान्तः इति पुल्लिङ्गे भवति, पुल्लिङ्गः इति पुल्लिङ्गे भवति। यद्यपि लिङ्गम् इति पदं सामान्यं पदं यदस्ति तत् नपुंसकलिङ्गे भवति। अत्र तु शब्दः इति अस्ति, तस्य विशेषणत्वेन तत्र लिङ्ग तत्र शब्दः भवति, तदर्थमेव तद् पुल्लिङ्गे भवेत्। सो तत्र अकारान्तः पुल्लिङ्गः शिष्यशब्दः इति उक्त्वा अनन्तरं तृतीया विभक्तिः एकवचनं तथा वदामः। अस्तु वा? अनन्तरं यदा वयं बालान् पाठयामः अथवा अन्यान् पाठयामः एवमेव पञ्च अंशाः एवमेव वदन्तु। तत्र कदाचित् विभक्तिं प्रथमं वदन्ति अथवा लिङ्गं वदन्ति, तथा न। प्रथमम् अन्तः, किम् अन्तं, किं लिङ्गं, कः शब्दः, का विभक्तिः, किं वचनं, तथा। तथैव क्रियापदविषये अपि धातुः कः, कस्मिन् अर्थे तस्य धातोः प्रयोगः सामान्यतया भवति, यथा गं गतौ तथा। कदाचित् वयं न जानीमः, चिन्ता नास्ति, धातुः पर्याप्तः। सो धातुः अनन्तरं तत्रापि किं पदम् इति भवति। किं पदं नाम परस्मैपदं वा आत्मनेपदं वा तथा। तत्र तु यदा धातुः इति पुल्लिङ्गे भवति तदर्थमेव परस्मैपदी, नकारान्तः पुल्लिङ्गः परस्मैपदिन् शब्दः। प्रथमा विभक्तौ एकवचने तत्र तु परस्मैपदी अथवा आत्मनेपदी अथवा उभयपदी इति भवति। तद् उक्त्वा अनन्तरं सकर्मकः वा अकर्मकः वा इति वक्तव्यम्। अनन्तरं तत्र कः लकारः इति वक्तव्यम्। अनन्तरं कः पुरुषः इति वक्तव्यं, किं वचनम् इति वक्तव्यम्। अस्तु वा? तत्र तु षड् अंशाः, नामपदविषये पञ्च अंशाः, क्रियापदविषये षड् अंशाः, तेन एव क्रमेण। अस्तु वा? सम्यक्। तर्हि धीमता भगिनी। धीमता तकारान्तः पुल्लिङ्गः, धीमत् शब्दः, तृतीया विभक्ति एकवचनं। हाँ, सम्यक्, तथा। अस्तु वा? तर्हि तत्र प्रथमं किं करणीयं, क्रियापदं किमिति ज्ञातव्यम्। अत्र तु पश्य इति अस्ति। पश्य इत्येव क्रियापदं। पश्य। हाँ, यदा प्रश्नः भवति कः पश्यतु इति भवति तत्र। अत्र तु प्रायः भिन्नप्रकारेण कृतं स्यात्। अत्र तु तत्र पश्यतु, कः पश्यतु, भवान्, त्वं पश्य इति तत्र उत्तरं भवति। कः पश्यतु इति प्रश्न, सामान्यप्रश्नः, त्वं पश्य इति उत्तरम्। अस्तु वा? त्वं पश्य, त्वं किं पश्य? त्वम् इत्युक्ते तत्र आचार्य इति भवति। आचार्य त्वं पश्य, आचार्य त्वं किं पश्य? अत्र तु कां किमपि भवति, कामपि भवति, चिन्ता नास्ति। कां पश्य, चमूं पश्य इति भवति वा? कीदृशीं चमूं? कीदृशीं चमूं? महतीं चमूं। अत्र महतीं चमूं। मम एकः प्रश्नः अस्ति। हाँ, एताम् अस्ति, महतीम् अस्ति, व्यूढाम् अस्ति, चमूम् अस्ति। सो कथं जानीमः कां पश्य उत्तरं चमूम् इति? हाँ, तत्र तु मुख्यं किमस्ति, इदानीं महतीम् इति विशेषणं किल, एताम् इति विशेषणं, व्यूढाम् इति विशेषणं, इत्यादिकं सर्वेषां तत् सर्वं विशेषणत्वेन भवन्ति। तत्र मुख्यं किम्, अत्र किम् अस्ति, एतत् सर्वं तत्र पुनः अहं यत् वदामि, पूर्वमपि उक्तवान् किल, चाय् मसाला चाय्। अत्र चाय् इत्युक्ते किं? द्रोण, हे आचार्य, त्वं चमूं पश्य, तावदेव। अथवा भवान् चमूं पश्यतु, सेनां पश्यतु, तावदेव। तद् मूलवाक्यम्। अनन्तरं तत्र अन्यानि पदानि योजयन्तः भवामः। कीदृशी चमूः, महती चमूः, एषा चमू, एताम्, एषा चमूः, एतां चमूं, केषां चमूं,
हा? महोदय परन्तु अर्थं न जानामि चेत् अन्वयरचनां रचयितुं न शक्नोमि खलु? अर्थं जानीमः एव। न न तत्र हा सत्यं तदवश्यकं। तत्पूर्वमेव वयम् अन्वयरचना कदा कुर्मः? तत्पूर्वं पदम् इत्युक्ते किं, पदानाम् अर्थः कः इत्यादिकं किञ्चित् जानीमः किल। अत्रापि यदा वयं पश्यामः, पदच्छेदं कुर्मः किल, पदच्छेदविषये एव तत्र इतोपि एकः तत्र भागः भवति, वयं न कृतवन्तः। प्रथमं तु श्लोकः, अनन्तरं पदच्छेदः, अनन्तरं पदविभागः, पदपरिचयः, अनन्तरं भवति पदार्थः इति, पदस्य अर्थः कः इति अपि तत्र प्रथमं सूचयामः। तेन वयम् अवगच्छामः, ओ एतत् पदम् अत्र। इदानीं किमस्ति अत्र, यदि वयम् एतत् पठामः किल, पश्येतां पाण्डुपुत्र एतामिति अस्ति। एतामिति भवति उदाहरणं, तत्र एतामिति कदा तस्य प्रयोगः भवति? शीतल भगिनी, एतामिति पदमस्ति, तस्य पदस्य प्रयोगं कदा करोति भवती? सर्वनामपदं खलु? हाँ सत्यं। कदा प्रयोगं करोति? पदम् इत्युक्ते किम्? विशेषणमेव। नाम सर्वनामपदानि विशेषणं। सर्वाणि विशेषणानि। विशेषणम् इत्युक्ते एकरीत्या गौणं। गौणं नाम नाट् प्रधानं। सो तत् एतामिति विशेषणं। विशेषणं भवति चेत् अनन्तरमित्येव। सो विशेषं मुख्यम्। इदानीं तत्र उत्सवसमये बहु तत्र पाकः क्रियते, परन्तु मुख्यतया तत्र अन्नं, सारः, क्वथितं तदेव मुख्यं किल। अनन्तरं तत्र मधुरम् आगच्छति, चित्रान्नम् आगच्छति, व्यञ्जनम् आगच्छति, इत्यादिकम् आगच्छति। परन्तु मुख्यतया अन्नम् अथवा रोटिका, अनन्तरं तन्निमित्तं किमपि तत्र रसः वा अथवा व्यञ्जनं वा तद् मुख्यतया भवति किल। तथा अत्रापि चमू इति मुख्यं पदं। तत्र आचार्य त्वं चमूं पश्य इति। अनन्तरं तत्र तदर्थमेव पुनः भवत्याः प्रश्नः इदानीं यदा आगतं, यः आगतः, अहम् उक्तवान् किल, तत्र पञ्चस्तम्भाः तत्र पदानि लिखन्तु इति। सो तत्र तेन किं भवति, क्रियापदं वयं जानीमः। अनन्तरं प्रथमा विभक्ति इत्युक्ते कर्तृपदं भवति। इत्युक्ते कालम् 1 and कालम् 5 तत्र योजनां कुर्मः। कालम् 1 मध्ये अन्य प्रथमा विभक्त्यन्त पदानि भवन्ति चेत् एकरीत्या एकमेव कर्तृपदम्, अन्यानि पदानि विशेषणानि भवन्ति तत्र। तथैव द्वितीयविभक्त्यन्तानि अपि तथैव। कर्मपदं सामान्यतया एकमेव भवति। सकर्मकः इत्युक्ते सकर्मकः केवलं द्विकर्मकः इति भवति। सः धातुः तत्र कर्मपदद्वयं भवति। यथा नयति, पुत्रः बालिकां शालां नयति अथवा पुत्रीं शालां नयति। तत्र नयति इति क्रियापदं द्विकर्मकः, तदर्थमेव पुत्रीं शालाम् इति कर्मपदद्वयं तत्। नो चेत् सामान्यतया एकमेव कर्मपदं भवति तत्र। सो इत्युक्ते एकं कर्मपदम् इत्युक्ते अन्यानि यत् तत्र इत्युक्ते द्वितीयविभक्त्यान्तानि पदानि भवन्ति, तानि सर्वाणि विशेषणत्वेन भवन्ति। तथा अवगतं महोदय। अस्तु। सो तर्हि पश्य, हे आचार्य पश्य, आचार्य चमूं पश्य। तत्र तत्रापि पुनः उदाहरणम् अहम् उक्तवान्। अहं किं करोमि इत्युक्ते मम अभ्यासः प्रथमं चमूम् इति अस्ति। चमूम् अस्ति किल, तत्र प्रथमं तु केषां चमूम् इति वक्तुं शक्नुमः, यथा पुस्तके अस्ति, अथवा कीदृशीं चमूं तदपि कर्तुं शक्नुमः, चिन्ता नास्ति। अस्तु वा? केषां चमूं? पाण्डुपुत्राणां चमूं, तेषां सेनां पश्य। अनन्तरं तत्र महतीं व्यूढाम् एताम् इति
योजयित्वा अनन्तरं तत्र पुनः व्यूढाम् इत्युक्ते केन व्यूढां द्रुपदपुत्रेण सः द्रुपदपुत्रेण इत्युक्ते तव शिष्येण द्रुपदपुत्रेण तव शिष्येण अनन्तरं सः न केवलं तद् सः धीमता धीमता द्रुपदपुत्रेण तव शिष्येण व्यूढाम् एतां मतीं पाण्डुपुत्राणां चमूं पश्य इति। आम् महोदय इदानीम् अन्यं मेलनं गन्तव्यं। अस्तु अस्तु चिन्ता चिन्ता धन्यवादः चिन्ता महोदय। चिन्ता गच्छतु अस्तु अस्तु अवगतं तत्र सो तथा भवति अस्तु वा तथैव अन्य श्लोकः तत्र अन्यत् किमस्ति धीमत् इति अस्ति तत्र भवन्तः जानन्ति तत्र तु किं धी इति यत् पदमस्ति तत्र अन्यत् कश्चित् अन्यः कश्चित् प्रत्ययः तत्र योजयामः तेन धीमत् इति भवति तत्र मतुप् इति भवति मतुप् इति तत्र प्रत्ययः तेन धीमत् इति तत्र भवति तेन किं भवति तत्र धीः इत्युक्ते बुद्धिः अस्ति इति धीमान् इति भवति अस्तु वा सो यत्र धीः अस्ति सः धीमान् यस्मिन् धीः अस्ति सः धीमान् इति तत्र तस्मिन् अर्थे तत्र भवति धीमत् इति सो तत्र कश्चित् विशेषः तत्र किं भवति यत्र उदाहरणं श्रीमान् इति भवन्तः जानन्ति श्रीमान् धीमान् बुद्धिमान् महोदय परन्तु अत्र प्रथमा विभक्ति पदं धीमत् एव खलु तदपि धीमान् एव आगच्छति वा धीमान् धीमान् एव धीमान् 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 धीमन्तौ धीमन्तः इत्येव धीमत् न धीमान् इत्येव भवति ओ धीमान् पुनः वदामि महत् महान् तदा एव धीमत् धीमत् तत्र किञ्चित् भिन्नं वदामि किमिति अत्र किमस्ति अत्र भवन्तः अथवा श्रुतवन्तः किल पूर्वं श्रीमान् हनुमान् हनुमान् हनुमत् हनुमान् अनन्तरं श्रीमान् बुद्धिमान् इत्यादीनि पदानि न तद् भिन्नं वक्तुमेव तद् वक्तुमेव इदानीं वदामि अत्र किम् अस्ति इत्युक्ते पुनः स्वराः सन्ति किल अ इ इत्यादिकम् अ अस्ति चेत् तत्र एषः एव प्रत्ययः मतु प्रत्ययः परन्तु तत्र किं भवति गुणवान् वान् इति भवति वा गुणवान् धनवान् रूपवान् तथा भवति आ नास्ति अन्यः कोऽपि स्वरः अस्ति उदाहरणं श्री तत्र तु इति अस्ति तत्र किं भवति मान् भवति मैन् मान् श्रीमान् धीमान् हनु उ अस्ति हनुमान् तथा अवगतं प्रत्ययः तु समानः मतुप् इत्येव प्रत्ययः परन्तु सः प्रत्ययः कुत्र गच्छति इत्युक्ते तत्पूर्वं तत्र यत् मूल शब्दः यः अस्ति तस्य अन्ते तस्य अन्तं किं तदनुगुणं तत्र एतद् रूपं भवति तस्य अनन्तरपदम् उदाहरणं तत्र गुण अन्तिमम् अक्षरं किं धन अन्तिमम् अक्षरं किं रूप अन्तिमम् अक्षरं किं इत्यत्र सर्वत्र वान् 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 इति भवति वान् तथा अस्तु वा धनवान् रूपवान् गुणवान् तथा अस्तु वा इदानीं श्री
तत्र आ नास्ति, इ अस्ति। धी इ अस्ति, आ नास्ति। हनु उ अस्ति, आ नास्ति। अत्र सर्वत्र मान् इति भवति। श्रीमान्, धीमान्, हनुमान् इति। अस्तु वा? सो कृपया भवन्तः इदानीम् अहं किम् उक्तवान्? धनवान्, रूपवान्, गुणवान् इति उक्तवान्। अनन्तरं श्रीमान्, हनुमान्, धीमान् इति उक्तवान्। एतद् विहाय अन्यानि पदानि भवन्तः चिन्तयन्तु इदानीं न गृहपाठरूपेण। अस्तु वा? सो यत्र वान् इति भवति इत्युक्ते अ इति अस्ति, यथा धनवान्, रूपवान् तथा। अनन्तरं तथैव तथा त्रीणि पदानि पर्याप्तानि। तथैव धीमान्, वीर्यवान्, श्रीमान्, हनुमान् तथा। वीर्यवान्, वीर्यवान्, सम्यक्, उत्तमम्। बुद्धिमान्, बुद्धिमान् तथा चिन्तयन्तु। अस्तु वा? सो मतुप् इति प्रत्ययः। अत्र किम् अस्ति? धी इति, धी, धीः, श्रीः, बुद्धिः इत्यादीनि पदानि कानि? कीदृशानि पदानि? ईकारान्त, इत्युक्ते नामपदानि किल? नामपदानि इत्युक्ते प्रातिपदिकम् अस्ति नामपदम्। अनन्तरं धीमान्, बुद्धिमान्, श्रीमान्, हनुमान् कीदृशानि पदानि? नामपदानि। नामपदानि। इत्युक्ते नामपदात् नूतनं नामपदम् आगतम्। यदा नामपदात् नूतनं नामपदम् आगच्छति तत्र किं वदामः? तद्धितान्तम् इति वदामः। किं वदामः? तद्धितान्तम्। इत्युक्ते मतुप् इति यः प्रत्ययः अस्ति सः कश्चित् तद्धितप्रत्ययः इति वदामः। अवगतम्? नामपदात् नामपदम् इत्युक्ते नामपदं नाम प्रातिपदिकं, प्रातिपदिकात् नूतनं प्रातिपदिकं यदा भवति तत्र कः प्रत्ययः? तद्धितप्रत्ययः एव। उदाहरणं जनकः, जानकी, वसुदेवः, वासुदेवः, विनीता, वैनतेयः, भारतं, भारतीयः। महोदय, तद्धितप्रत्ययः मतुप्रत्ययः न एकं तद्धितप्रत्ययः तु अम्ब्रेला। मतुप् इति कश्चित् प्रत्ययः तत्र। स्वीट्स् अंड जामुन डिफरेंस अवगच्छति वा? स्वीट्स् अंड जामुन, स्वीट्स् तद्धित प्रत्ययः, जामुन मतुप् प्रत्ययः। ल्यपन्त तानि अपि तद्धित प्रत्ययाः भिन्नं वा? तद् भिन्नं, तद्भिन्नं। संस्कृत व्याकरणे सामान्यतया ते वदन्ति पञ्च प्रत्ययगणाः सन्ति, ग्रुप्स् पञ्च। प्रथमं तु सुप् प्रत्ययः, सुबन्तम् इति वदामः। सुप् प्रत्ययाः, सुप् प्रत्ययगणः 21। सप्त विभक्तयः त्रीणि वचनानि, 7 × 3 21। प्रति विभक्ति प्रति वचनं तत्र एकः सुप् प्रत्ययः भवति। अनन्तरं तिङ् प्रत्ययः इति वदामः। तद् तिङ् प्रत्ययगणः इति वदामः। तत्र तु 18। किमर्थं? पुरुषत्रयं, वचनत्रयं। सो 3 × 3 9 परस्मैपदीनां, तथैव आत्मनेपदीनामपि 3 × 3 9 9 9 18। प्रश्नः आगच्छति, तत्तु 10 लकाराः सन्ति किल? लट् लकारः अस्ति, लिट् लकारः अस्ति, लुट् लकारः अस्ति। तत्र किं भवति? तत्र रीप्लेस् भवति तावदेव। आरम्भे लट् लकारस्य एव वयं वदामः। तत्र तत्र वदामः लट् लकारे एते प्रत्ययः। लिट् लकारः भवति चेत् लट् लकारः गच्छति, लिट् लकारस्य प्रत्ययः गच्छन्ति। तत्र तावदेव। उदाहरणम्, इदानीं रात्रिभोजनं भवति। रात्रिसमये भोजनं भवति चेत् तदा एव पक्वम् इत्यादिकं। किञ्चित् कालं
तद् गच्छति अनन्तरदिने किं भवति तद् नूतनतया पक्वम् इति न भवति, भिन्नं भवति। तत्र वयं किं कुर्मः, अन्यत् किमपि योजयामः। तथा अत्रापि लट् लकारे फ्रेश् इति चिन्तयन्तु, लिट् लकारः पूर्वम् अन्यत् किमपि तद् निष्कास्य नूतनं योजयामः। तथा तावदेव 18 सन्ति। कुत्र थिङ् प्रत्ययः, सुप्रत्ययः 21, थिङ् प्रत्ययः 18। एतद् विहाय तत्र तद्धितप्रत्ययाः इति वदामः। तद्धितं मुख्यतया कृत् प्रत्ययः, कृत् प्रत्ययगणः इति वदामः। तदेव गतवान्, गतः, गन्तुं, गत्वा, गच्छन् इत्यादि तत्र यानि पदानि सन्ति तेषु पदेषु अन्ते कृत् प्रत्ययः इति अस्ति। कृत् प्रत्ययः प्रायः 140 सन्ति, 140 अथवा 141 प्रायः तत्र अस्ति वा कृत् प्रत्ययः सन्ति। सो सुप्रत्ययगणः, थिङ् प्रत्ययगणः तद् टाप् लेवल्। किमर्थमित्युक्ते यत्किमपि पदं भवतु, सुबन्तं भवतु, तिङन्तं भवतु किल, तदर्थं टाप् लेवल् इति वदामः। तस्य अधः भवति कृत् प्रत्ययगणः। एवं तत् कृत् प्रत्ययः कुत्र गच्छन्ति, केवलं धातोः अनन्तरमेव गच्छन्ति, न तु अन्यत्र। यथा थिङ् तथा कृत् अपि केवलं धातुः तदनन्तरमेव गच्छति, अन्यत्र न गच्छति। अस्तु वा। अनन्तरं भवति तद्धितप्रत्ययगणः। सो तद्धितप्रत्ययः कुत्र गच्छति, इट् ओन्ली गोस् आफ्टर् प्रातिपदिकं, नाट् धातु। अस्तु वा। सो प्रातिपदिकस्य अनन्तरमेव तद्धितप्रत्ययः आगच्छति। यथा इदानीं मतुप्, धी प्लस् मतुप्, धीमत् इति भवति। अवगतम्? अनन्तरं सो किं जातं, सुप्रत्ययगणः, थिङ् प्रत्ययगणः, कृत् प्रत्ययगणः, तद्धितप्रत्ययगणः। तद्धितप्रत्ययः तु अनेके सन्ति, टु मेनि तत्र। तदर्थमेव कौण्ट् एव न वयं न लिखामः। अस्तु वा। अनन्तरं भवति पञ्चमः गणः। इदानीं किं जातं, तत्र कृत् प्रत्ययः इत्युक्ते किं भवति कृत् प्रत्ययः वा। इदानीं भवन्तः केमिस्ट्रि जानन्ति वा? किञ्चित्। सो केमिस्ट्रि मध्ये उदाहरणं किं वदामः, H2 + O2 = 2H2O इति वदामः किल। तत्र किमपि तत्र 2H2 किमपि अस्ति, तत्र फार्मुला भवति। तथा इन्पुट् अपि अस्ति, औट्पुट् अपि अस्ति तत्र। इदानीं यदा कृत् प्रत्ययगणः अस्ति तत्र इन्पुट् किम् अस्ति, धातुः अनन्तरम् आगच्छति। धातुः इन्पुट् तत् कृत् प्रत्ययनिमित्तं धातुः इन्पुट् अस्ति। औट्पुट् किम् अस्ति, अन्यत् पदम् आगच्छति, सुबन्तम् आगच्छति, नामपदम् आगच्छति। धातुः इन्पुट् अस्ति, परन्तु औट्पुट् किम् अस्ति, गतवान्। अत्र 7/3 नामपदं भवति तत्र। तत्र सुप् अण्ड् थिङ् तत्र मा गच्छामः। अस्तु वा। कृत् प्रत्ययविषये किम् अस्ति, इन्पुट् अस्ति धातुः, औट्पुट् अस्ति प्रातिपदिकम् इति वदामः। औट्पुट् प्रातिपदिकं। किमर्थमित्युक्ते प्रातिपदिकम् अनन्तरं सुप् आगच्छति। तदर्थमेव सुबन्त सुप्रत्ययविषये थिङ् प्रत्ययविषये किमपि न चिन्तयामः, टाप् लेवल् अस्ति तद्। अत्र किम् अस्ति, कृत् प्रत्ययविषये तत्र इन्पुट् अस्ति धातुः, औट्पुट् अस्ति प्रातिपदिकम्। तद्धितप्रत्ययविषये किं भवति, इन्पुट् किम् अस्ति, औट्पुट् किम् अस्ति, प्रातिपदिकमेव। अवगच्छन्ति वा। धी इति प्रातिपदिकं वा नामपदं वा वदामः। नामपदम् अनन्तरं भगिनी, मूलं किं, प्रातिपदिकम् अथवा धातु। प्रातिपदिकं, इन्पुट् औट्पुट्, नूतन प्रातिपदिकं। तदेव प्रातिपदिकं मीन् नूतनं, मीन् इत्युक्ते नूतनमेव भवति, सत्यं, परन्तु औट्पुट् प्रातिपदिकमेव। कृत् विषये किम् अस्ति,
धातुः इन्पुट् प्रातिपदिकम् प्रातिपदिकम् औट्पुट् out. तद्धितविषये प्रातिपदिकम् इन्पुट् प्रातिपदिकम् औट्पुट् सो तथा अस्ति चेत् इदानीं चिन्तयन्तु धातुः ए इति चिन्तयामः प्रातिपदिकं बि इति चिन्तयामः अस्तु वा सो इन् कृत् विषये वी हैव गॉट ए टू बी राइट आम् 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 अवगच्छन्ति किल ए टू बी अस्तु वा नौ तद्धितविषये B1 to mean B to B एव अस्ति B to B एव अस्ति what is left over प्रातिपदिकं B to A B to B A. to A is left over A to A is left over प्रातिपदिकं इनपुट एंड Dhatu is output. लिखन्तु A to B right कृत् A to B कृत् यत्र प्रथमम् एते लिखतु धातुः equals A प्रातिपदिकम् is equal to B इति लिखित्वा अनन्तरं लिखन्तु A arrow mark B कृत् इति लिखन्तु कृदन्ताः इति अथवा कृदन्तानि इति अनन्तरं B arrow to B तत्र तु तद्धितान्तानि तद्धिताः अस्तु वा इदानीं किम् अपेक्षितं प्रथमं B to A आवश्यकं B to A and A to A B to B अभवत् किल B to B अभवत् B to B एव तद्धिता अस्माकं कृते किम् अपेक्षितं B to A आवश्यकम् अनन्तरं A to A आवश्यकं किल प्रातिपदिकात् धातुः धातुतः धातुः आवश्यकम् इदानीं तद् द्वयं कर्तुम् अन्यत् कश्चित् गणः अस्ति सः गणः भवति सनादयः सनादि प्रत्ययगणः सनादि सन् आदि सनादि हैफन् प्रत्ययः हैफन् गणः सनादि प्रत्ययगणः अत्र 12 एव सन्ति अस्माकम् अदृष्टं 12 एव सन्ति 12 प्रत्ययाः सन्ति सनादयः इति एतेन सर्वम् एव्रिथिंग कवर्ड नाउ right nothing else is there everything is covered सनादि प्रत्ययः धातु इनपुट धातु आउटपुट प्रातिपदिकम् इनपुट प्रातिपदिकम् इनपुट धातु आउटपुट so सनादि किं करोति आउटपुट always dhatu always dhatu right output is always dhatu with sanadi with krut pratyaya output is pratipadikam with tadhita also pratipadikam astu va so 3 and I mean 1 2 3 4 5 यथा भवन्तः लिखितवन्तः सुप्रत्ययगणः तिङ् प्रत्ययगणः कृत् प्रत्ययगणः तद्धित प्रत्ययगणः सनादि प्रत्ययगणः इति so the output of 3 and 4 is pratipadikam the output of 5 is dhatu अस्तु वा अत्र अनन्तरं तद्धित प्रत्यय मध्ये एव ल्यबन्त त्वान्त तद् कृत् आम् अस्तु लेप् इत्यादिकं कृत् एव किमर्थं धातुः धातुतः नामपदम् अस्तु तद्धित प्रत्यय मतुप् इतोपि किमपि अस्ति वा महोदय बहु अस्ति मतुप् इति एकं बहु अस्ति तत्र तु तत्र किं भवति तत्र प्रत्ययानां नामानि अहं न स्मरामि इदानीम् अनेके प्रत्ययाः सन्ति मतुप् इति एकम् इदानीं अपत्यम् इति वदामः अपत्यं नाम उदाहरणं वसुदेवः वासुदेवः अपत्यं वसुदेवस्य अपत्यं वासुदेवः इति पुमान् वसुदेवस्य अपत्यं पुमान् वासुदेवः इति तत्र विग्रहवाक्यरूपेण भवति तत्र कश्चित् प्रत्ययः आगच्छति सः प्रत्ययः किं करोति
वसुदेव इति अस्ति किल, तत्र वृद्धिं करोति, तेन वासुदेव इति आगच्छति। अस्तु वा? तथैव जनक इति अस्ति, तत्र तु आरम्भे जानकी न भवति। तत्र तु तत्र किं भवति, प्रथमं तु जनक, अनन्तरं जानक इति भवति, अनन्तरं स्त्री प्रत्ययः तत्र आगच्छति, तेन जानकी भवति। तथैव विनीता वैनतेयः, तत्र तु सुलभं, विनीता इति अस्ति, तत्र अपत्यं पुमान् वैनतेय इति तथा भवति। एवं बहु अस्ति। मतुपिति एकं, वयं पश्यामः, यदा पश्यन्तः भवामः तत्र उदाहरणम् अत्रैव महती व्यूढा अस्तु, महेश्वास समायुधि, अत्रापि बहु भवन्ति तत्र। महोदय अनन्तरं पश्यामः। महोदय तरप् तमप् तदपि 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 सनाति प्रत्ययगणः वा? सनादिन भगिनी भगिनी, तद्धित तद्धित अन्यतरः, अन्यतमः, अन्य इति एकं प्रातिपदिकं, तत्र तरा इति गच्छति, अन्यतरः इति भवति। सो प्रातिपदिकं टु प्रातिपदिकं तद्धित। भवन्तः तदेव चिन्तयन्तु, दिस् फार्मुला। मूलं किम्, अनन्तरं किम् आगच्छति, तदनुगुणं कृदन्तः वा तद्धितान्तः वा अथवा सनाद्यन्त्यः वा इति भवति। अस्तु वा? महोदय, प्रत्ययानां विषये सम्यक् विवरणं दत्तवन्तः भवान्, दत्तवान् भवान्, धन्यवादः। अस्तु, तर्हि वयम् अग्रे सरामः। तथैव तत्र समयः अपि जातः। अत्र शूरा महेश्वास भीमार्जुन समायुधि यूधानो विराटश्च द्रुपदश्च महारथः इति भवति। अत्र तु अनेके विसर्ग संधि सहितानि पदानि सन्ति। अत्र इति अव्ययम्, अत्र तत्रापि तदैव अव्ययानि कुत्र आगच्छति महोदय? अव्ययानि कुत्र आगच्छति? दट् 5 मध्ये अव्ययानि एकक्षणं। संस्कृतव्याकरणानुसारं पदद्वयमेव, नामपदं क्रियापदम्। क्रियापदं वा नास्ति, नामपदमेव, परन्तु अत्र किञ्चित् तदा अस्ति खलु, मेबि प्रथमं चिन्तयन्तु। नामपदं नामपदं वा तदेव अहं कृतवान्, टाप् लेवल् सुबन्तं तिङन्तं टाप् लेवल् अस्ति तत्र। तत्र विवाहसमये तत्र गणद्वयं भवति, वरस्य जनाः, वधोः जनाः, अन्य कोऽपि नास्ति तत्र। यदा वयं तत्र कोऽपि गच्छति, प्रथमं पृच्छति वरस्य जनः वा अथवा वधूपक्षस्य जनः वा इति पृच्छन्ति किल, अन्यत् किमपि नास्ति तत्र। तथा सुबन्तं तिङन्तं तावदेव तथा। सो अनन्तरम् अव्ययम् इत्यादिकम् आगच्छति। यदि अव्ययं नामपदम् इत्युक्ते तत्रापि अव्ययस्यापि सप्तसु विभक्तिषु त्रिषु वचनेषु त्रिषु लिङ्गेषु रूपाणि भवन्ति। तत्र सुप्रत्ययः लोपः भवति तस्य, तेन रूपं तथैव तिष्ठति। उदाहरणं यथा वयं रामः रामो रामाः, रामं रामो रामान् इति वदामः, अत्रापि च च च च च च च च च इत्येव वदामः। अत्रापि रूपम् अस्ति इति, परन्तु रूपम् एकमेव भवति, तदर्थमेव तत्र लोपः भवति, रूपं समानम् इति उक्त्वा रूपाणि न लिखामः तावदेव। मम चिन्तनमस्ति, अव्ययम् इत्युक्ते विभक्तिरूपाणि न भविष्यति, तदेव सत्यं सत्यं, विभक्तिरूपाणि परन्तु तत्र किं भवति, लोपः भवति किल, तदर्थमेव मूलं रूपमेव तिष्ठति। सर्वत्र मूलं रूपमेव अस्ति। सप्तसु विभक्तिषु
त्रिषु लिङ्गेषु त्रिषु वचनेषु तदर्थमेव वयं रूपाणि न वदामः तावदेव एकमेव रूपम् अस्तु अत्र इति अव्ययं तत्रापि अत्र अत्र इति अस्ति किल तद्धितप्रत्ययः त्रसिल् इति वदामः तत् वा ओ एवं त्रसिल् तदेव इति अव्ययमपि अत्र तद्धितप्रत्यय तद्धितप्रत्ययः अत्र इति अव्ययं परन्तु तद्धितान्त शूराः शूराः महेश्वासाः महेश्वासः इत्युक्ते तत्र सम्यक् रीत्या एवं तत्र धनुर्विद्यायां निपुणाः कुर्वन्ति इति इषुः इति तत्र अनन्तरं भीमार्जुनसमाः इत्युक्ते भीमः अस्ति अर्जुनः अस्ति भीमार्जुनसमाः तत्र भीमार्जुनसमाः युधि युधि तत्र युद्धे इति अर्थः अनन्तरं युयुधानः विराटः च द्रुपदः च महारथः तत्र द्रुपदः महारथः तस्य कृते तद् विशेषणं भवति अत्र इत्युक्ते अस्मिन् युधि महेश्वासाः शूराः महेश्वासाः भीमार्जुनसमाः सन्ति कानिचन नामानि स्वीकरोति तत्र युयुधानः इति अस्ति विराटः इति अस्ति अनन्तरं द्रुपदः महारथः द्रुपदः अस्ति इति सः वदति अस्तु वा एवं तत्र किञ्चित् भवन्तः पठन्तु पठित्वा तत्र मुख्यतया महेश्वासाः इति महान् तत्र इत्युक्ते सः तत्र तु समस्तपदं महेश्वासः इति तत्र तत्रापि किं भवति बहुभिः समासः स्यात् तत्र यः महान् महाइश्वासः महेश्वासः किञ्चित् अहं पठित्वा वदामि तत्र किम् इति अस्तु वा अहं न स्मरामि इदानीं तत्र समासः इत्यादि अत्रापि तदा एव प्रश्नः मम प्रश्नः सपोस् द्रुपदः अस्ति कथं जानीमः महारथः द्रुपदस्य विशेषणम् इति तत्र तु सत्यं कथं जानीमः इति सामान्यतया तत्र किं भवति उदाहरणम् अत्र तु युयुधानः अस्ति विराटः अस्ति द्रुपदः अस्ति किल सो तत्र महारथः इति द्रुपदः इति अस्ति अनन्तरम् आगच्छति तदर्थमेव महारथः द्रुपदः इति भवति तद् एकरीत्या चिन्तनं द्वितीयचिन्तनं किं भवति एतत्तु भगवद्गीता कुत्र अस्ति महाभारते अस्ति महाभारतं नाम किं कथा अस्ति वयं यदि कथां पठामः विराटः द्रुपदः तयोः मध्ये कः श्रेष्ठः महाभारतकथां जानीमः विराटस्य अपेक्षया द्रुपदः किञ्चित् श्रेष्ठः भवति एकरीत्या किमर्थं प्रथमं तु द्रौपद्याः पिता अस्ति अनन्तरं द्रोणः द्रुपदः तयोः आरम्भे मैत्री आसीत् अनन्तरं शत्रुत्वम् आगतं तेन एव महाभारतं जातमित्यपि एकं कारणं तत्र तदनुगुणं सः महारथः तत्र योजयामः इतोपि अत्र द्रुपदः च महारथः अस्ति खलु सो कथं तत्र तु द्रुपदश्च इति महारथः इत्युक्ते महारथः द्रुपदः भवत्याः प्रश्नः कः किमर्थं द्रुपदः किमर्थं मध्ये च अस्ति द्रुपदः महारथः मध्ये च अस्ति खलु च वै इत्यादिकं पदानि अव्ययानि यानि भवन्ति कदाचित् तत्र श्लोके तत्र इत्युक्ते आवश्यकं योजयामः कदाचित् श्लोके न आवश्यकं तथापि योजयामः किमर्थमित्युक्ते छन्दसः कारणं तत्र इत्युक्ते उदाहरणं युयुधानो विराटश्च इति अस्ति युयुधानो
विराटश्च तत्र तु अष्टपदानि अभवन् अस्तु वा तथैव द्रुपदश्च महारथः तत्रापि चत्वारि चत्वारि अष्ट अभवत् यदि च न योजयामः किं भवति द्रुपदः 3 + न 4 महोदय 7 मम तदहम् अवगच्छामि मम प्रश्नः सपोज फॉर मीटर आवश्यकं चेत् द्रुपदः महारथश्च इति अपि लेखितुं शक्यते खलु मध्ये द्रुपदः न तत्र सत्यं तथा लेखितुं शक्नुमः परन्तु इतोपि अन्यदपि अस्ति छन्दसि तत्र गणः इति वदन्ति तत्र भिन्नानि अक्षराणि तत्र भवन्तु इत्यपि अस्ति सो तदनुगुणं ते योजयन्ति अस्तु वा अस्तु महोदय इदानीं वयं तदर्थमे अन्वयरचना अस्ति किल इदानीं तु आरम्भे अस्ति अधुना तु द्रुपदः महारथः द्रुपदश्च महारथः इति अस्तु महोदय तत्र महेश्वासाः भीमार्जुनसमाः पदद्वयोः अपि विराटः युधानः तेषामेव प्रथमं तु सः वदति अस्मिन् युद्धे शूराः महेश्वासाः भीमार्जुनसमाः तादृशाः सन्ति ते के युधानः विराटः द्रुपदः इति वदति सः विशेषणं नास्ति खलु भगिनि अग्रिमं श्लोकमपि नामानि एव आगच्छन्ति खलु अत्र तु वाक्यद्वयम् इति चिन्तयन्तु प्रथमं वाक्यं भवति अस्मिन् युद्धे भीमार्जुनसमाः महेश्वासाः शूराः सन्ति कीदृशाः शूराः भीमार्जुनसमाः शूराः पुनः कीदृशाः शूराः महेश्वासाः शूराः सन्ति महेश्वासाः इत्युक्ते ये सम्यक् रीत्या धनुर्विद्यां जानन्ति तादृशाः इति अर्थः अस्तु वा सन्ति अनन्तरं तद् जनरल् उक्तवान् सः ते के इदानीं तु सः एकैकं सः स्वीकरोति येन अत्र तु किम् अस्ति एतत्तु आरम्भः युद्धस्य इतोपि इत्युक्ते भीष्मः एव सेनापतिः तत्र न तु द्रोणः परन्तु एषः दुर्योधनः भीष्मं गत्वा वक्तुं न इच्छति तत्र किमर्थं भीष्मः प्रथमम् एतत् एषः वदति न शृणोति इति एकं द्वितीयं तात्सारं करोति द्वितीयम् इत्यादिकम् अस्ति तत्र तदर्थमेव परन्तु भीष्मः जानातु इति कृत्वा स एषः द्रोणं वदति अनन्तरम् अग्रे वदति एतादृशः भीष्मः अस्माकं सेनापतिः अस्ति तस्य रक्षणं वयं कुर्मः इति अनन्तरश्लोके अपि वदति एषः महोदय क्षम्यतां महोदय अहं गच्छामि अस्तु पाठशालां समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्ति शान्ति शान्तिः तो पुनः अग्रिम सप्ताहे